न चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि पतञ्जलिं प्राञ्जलिरानतोऽस्मि। सर्वेभ्यो नमो नमः। अद्य लघुसिद्धान्तकौमुद्याः हल संधि प्रकरणे भवतां सर्वेषां हार्दं स्वागतम्। आगच्छामः। हल संधिः अथ हल संधिः। इदानीं हल संधिः। इतः पूर्वम् अच् संधिः आसीत्। अच् सन्धौ नियमः सामान्यतया नाम्ना एव वयं स्वीकुर्मः। अच्सु एव संधि। अच् संधि पूर्वमपि अच् परमपि अच्। इदानीम् अस्माकम् एषा धारणा आसीत्, परं हल् सन्धौ तथा नास्ति। अत्र कदाचित् स्वरस्य योगः अपि भवति। अतः पूर्वं हल् परं हल् तदा हल् संधि एवं न चिन्तनीयम्। यथा अच् सन्धौ आसीत्, पूर्वमपि अच् परमपि अच्, अतः अच् संधि। इदानीम् अच्सु हल्सु अपि संधिः भवति। अथवा एवं स्वीकरणीयम्, अच् निमित्तम् अच् वर्णं निमित्तीकृत्य अपि हल् संधिः भवति। अतः एषा धारणा न स्वीकरणीया। यथा अच् पूर्वम् अच् परं तदा अच् संधि, तथैव हल् पूर्वं हल् वर्णः पूर्वं परं यदा भवति तदैव हल् संधि एवं न चिन्तनीयम्। अस्तु, अग्रे प्रकृतम् अनुसरामः। सूत्रमस्ति तावत् स्तोः श्चुनाश्चुः। स्तोः श्चुनाश्चुः। पाणिनि अष्टाध्याय्याः अष्टम अध्यायस्य चतुर्थपादस्य 40तमम् इदं सूत्रम्। अस्य अर्थः किमस्ति? अर्थः कः तावत् चिन्त्यतां। सकारतवर्गयोः शकारचवर्गाभ्यां योगे शकारचवर्गौ स्तः। यथा रामश्चमस्येते। अत्र दन्त्यसकारः रामस् इत्यत्र। तो सूत्रमागतम्, यदि सकारतवर्गयोः शकारचवर्गाभ्यां योगे शकारचवर्गौ स्तः। अत्र किमस्ति? स्तोः स्थानषष्ठी सकारतवर्गयोः स्थाने। स्तोः सकारतवर्गयोः स्थाने, अर्थात सकार और तवर्ग त थ द ध ना की जगह, ना के स्थान में। चुना सकार चवर्गाभ्याम योगे, तालव्य शकार और चवर्ग च छ ज य, च छ ज झ य इत्येतेषां वर्णानां यदि योगः भवति, योगः इत्युक्ते पूर्वं भवेत् परं भवेत्। यस्य स्थाने अस्माभिः यत्किमपि करणीयं, यत्किमपि कार्यम् अभीष्टमस्ति, ततः पूर्वं परं वा कदाचित् योगः सम्बन्धः भवेत्। तर्हि किं भवति? यदि एतेषां तालव्यषकार च छ ज झ य इति तालव्यवर्णानां योगः भवति चेत् तादृक्
दन्त्य सकार और त थ द ध न इत्येतेषां स्थाने सकारस्य दन्त्य सकार स्थाने तालव्य सकारः अथ च त थ द ध न इत्येतेषां वर्णानां स्थाने क्रमशः च छ ज झ ञ इति भविष्यन्ति। अयं सामान्यतया अस्य सूत्रस्य अर्थः। रामस्येते रामसिति सकारान्तं दन्तसकारान्तं शेतेति अस्ति रामः शेते। तो अत्र किमस्ति तत्र दन्तशकारात् परं शेते इत्यस्य तालव्यषकारः अस्ति। अतः तस्य तादृक् दन्त्यसकारस्थाने तालव्यषकारः सञ्जातः। अतः रामस्येतेति रूपसिद्धिः। तथैव रामश्चिनोति अत्र चकारे योगः अस्ति तथा दन्तसकारस्थाने तालव्यषकारः। सतचित् अत्र तकारः अस्ति चकारस्य योगे कृते सति पूर्ववर्णात् दन्त्यस्थानीय अर्थात् तवर्गस्य पूर्ववर्णः अस्ति तर्हि च वर्गस्य प्रथमवर्णः यो भविष्यति तकारस्य स्थाने चकारे कृते सति सच्चित्। अनेनैव प्रकारेण सारिङ्गिन् नकारः अस्ति पञ्चमः वर्णः तस्य स्थाने चकारस्य वर्गस्य अन्तिमवर्णः ञकारः भविष्यति चेत् सारिङ्गिन् जयः। अनेन प्रकारेण एतेषां रूपसिद्धिः सञ्जायते अर्थात् सन्धिः दृश्यते। अत्र एवं चिन्तनीयं यत् सर्वेषां वर्णानां यत् परिवर्तनं जातं यस्य वर्णस्य भवतु दन्तसकारस्य अथवा तकारस्य अथवा नकारस्य स्थाने यत् जातम् अनयोः यत् परिवर्तनं एतेषां वर्णानां यत् परिवर्तनं जातम् अर्थात् आदेशः एव भवति तस्य स्थाने अयम् एषः सन्धेः परिणतिः आदेशत्वेन अस्ति अत्र इति अस्माभिः एतत् सर्वम् अवधेयम्। तो एवं रामस्येते रामश्चिनोति सच्चेत् सारिङ्गिन् जयः। सर्वत्रैव परमात्मनः एव चिन्तनमस्ति अर्थात् अस्माकं जीवनम् अनेन अस्माभिः किं ज्ञायते अनेन किं ज्ञेयम् यदत्र एतानि उदाहरणानि निवेशितानि आचार्यैः अनेन ज्ञायते यदस्माकं जीवनं हल्वदेव अस्ति व्यञ्जनानुगुणमेव अस्ति परं जीवानां गतिः परमात्मानं विना अर्थात् परमात्मनः परित्यज्य अस्माकं गतिः नास्ति। यथा अस्माभिः सर्वैरेव भगवद्भक्तिः करणीया अनेन प्रतीयते यत् पश्यन्तु भवन्तः रामस्येते रामः शयनं करोति इति रामस्येते। यदि रामश्चिनोति परमात्मनः परकानि उदाहरणानि परमात्मपरकं सर्वमेवत्र उदाहृतम्। अतः अनेन ज्ञायते सन्धिविषयज्ञानेनापि ज्ञायते यत् सन्धिः कुत्र कथा भवेत् सन्धेः फलं किं वस्तुतः यत् वर्णात्मकं सर्वं दृश्यम् यद्यपि वर्णानामपि एते किं सन्ति अक्षराः अविनाशी वर्णाः एतेपि परमात्मभूताः। अतः एतेषामपि हल् वर्णानां सन्धिः अथवा अच् वर्णानां अल् वर्णानां सर्वत्र सन्धि विषये हल् सन्धौ प्रथममेव आदावेव उदाहरणरूपेण अस्माकं तथा गतिः भवेत् यथा जीवानां गतिः परमात्मनः स्मरणे एव अस्ति भक्तावेव वर्तते। अतः अस्माभिः भगवद्भजनं परमात्मनः स्मरणं प्रकृतेः संरक्षणम् अस्माकं या परंपरा तस्याः परंपरायाः भारतीयाः संस्कृतेः पालनम् अस्माभिः सर्वैरेव करणीयम्। नो चेत् अस्माकं
तथा प्रतिष्ठा अस्माकं राष्ट्रस्य तथा प्रतिष्ठा कदापि भवितुं नार्हति। अनेन प्रथमेनैव हल्सन्धौ प्रथममेव आदावेव अनेन प्रकारेण परमात्मनः वैशिष्ट्यं प्रदर्शितं। सारङ्गिञ्जयः सारङ्गी तो अनेन सत् चित् अस्माकं यदा यावत्पर्यन्तं चित् सत्त्वात्मकं न भवति तावत्पर्यन्तं परमात्मनः प्राप्तिः न सम्भाव्यते। अतः रामश्चिनोति स एव सम्यक् मानवः यः रामस्य चयनं करोति जीवने। राम इत्युक्ते दशरथापत्यमेव न क्रियते। राम इत्यनेन रमन्ते योगिनो अस्मिन् इति रामः। योगिनः यत्र आत्मनः सर्वमपि तपश्चर्यां विदधति तादृशः रामः। अतः अत्र एवम् आदावेव उदाहरणेषु बहु तत्र गाम्भीर्यं वर्तते, तदपि चिन्तनीयम् अस्माभिः। अग्रिमं सूत्रमस्ति सात्। सात्परस्य तवर्गस्य चुत्वं न स्यात्। सात्परस्य तवर्गस्य यदि तत्र उक्तमस्ति पूर्वं यथा प्रयोगः अस्ति विश् नः प्रस् नः, अत्र प्रस् विस् इत्यत्र तालव्यषकारः अस्ति। ततः परं तवर्गस्य नकारः पञ्चमः वर्णः अस्ति। तो तत्र नकारस्य स्थाने ञकारस्य प्राप्तिः चवर्गस्य प्राप्तिः स्तोः श्चुनाश्चुः इति सूत्रेण। यतोहि सकार चवर्गाभ्यां योगे सकार तवर्गयोः स्थाने शकार चवर्गौ स्तः। तो शकार चवर्गौ तस्य प्राप्तिः अस्ति। अत्र किं भविष्यति? नकारस्य स्थाने पञ्चमवर्णस्य ञकारः, पञ्चमवर्णः यः चवर्गस्य पञ्चमो वर्णः ञकारः तस्य प्राप्तिः अस्ति स्तोश्चुनाश्चुः इति सूत्रेण। परं तं प्रपाद्य अत्र किमस्ति सूत्रमस्ति शात्। सकारात् परं तालव्यषकारात् परं यदि तवर्गः भवति तत्तवर्गस्य स्थाने चवर्गो न भवति, तवर्गस्य चुत्वं न स्यात्। अतः विष्णः प्रश्नः इत्येतेषां सिद्धिः यत्र स्तोः श्चुनाश्चुः इति सूत्रस्य प्रवृत्तिः न, तस्य निषेधः सञ्जातः। अग्रिमं सूत्रमस्ति ष्टुनाष्टुः। ष्टुनाष्टुः स्तोः ष्टुना योगे ष्टुः स्यात्। अत्रापि अस्ति ष्टुनाष्टुः। स्तोः इति सूत्रस्य अनुवृत्तिः, स्तोः इति पदस्य अनुवृत्तिः स्तोश्चुनाश्चुः इति सूत्रात्। तो स्तोः इति पदस्य अत्र अन्वयः सञ्जायते, अर्थात् सकार तवर्गयोः स्थाने सकार मूर्धन्यषकार षकार टवर्गौ स्तः। कदा? षकार मूर्धन्यषकारो टवर्गयोः योगे। यदि षकार टवर्गयोः योगः भवति तदा पश्यन्तु स्तोः ष्टुना योगे ष्टुः स्यात्। सकार तवर्गयोः स्थाने षकार टवर्गौ स्तः। कदा? षकार टवर्गाभ्यां योगे। रामस् षष्ठः अत्र अस्ति, रामस् षष्ठः। अत्रापि यद्यपि रामस् षष्ठः अत्र तस्य सूत्रस्य प्रवृत्ति नास्ति स्तोः श्चुनाश्चु, यतोहि तत्र उक्तं सकार चवर्गाभ्यां योगे। अत्र तालव्यस्य नास्ति, मूर्धन्यषकारस्य योग। अतः ष्टुनाष्टु अस्य सूत्रस्य प्रवृत्तिः अस्ति। अनेन सूत्रेण यः तत्र दन्तषकारः रामस् इत्यत्र तस्य मूर्धन्यषकारेण योगे सति तत्र मूर्धन्यषकारः सञ्जातः, अतः रामश्षष्ठः। अनेनैव प्रकारेण रामश्टीकते। रामस् तत्र दन्तषकारः तस्य स्थाने मूर्धन्यषकारे कृते रामश्टीकते। पेष्टा पेस् दन्तषकारः तस्य स्थाने टा इत्यस्य योगे कृते योगे सति तत्र तस्य दन्तषकारस्थाने मूर्धन्यषकारादेशः। तो पेष्टा तट्टीका तत्
टीका। अत्र तकारः अस्ति, तकारस्य स्थाने टकारे कृते तट्टीका। चक्रिन् ढौकशे टवर्गस्य योगे सति नकारस्य स्थाने ट ठ ड ढ ण इति णकारे कृते चक्रण्ढौकशे इति संजातम्। न पदान्तात् टोरणाम् सूत्रमस्ति, न पदान्तात् टोः अनाम्। पदान्तात् टवर्गात् परस्य अनामः स्तोः स्टुर् स्तोः स्टुर् न स्यात्। निषेध सूत्रमस्ति एतत्। सट् सन्तः अस्ति, यथा सट् सन्तः। अत्र किमस्ति? टवर्गयोगः अस्ति। सन्तः इत्यत्र दन्तसकारः अस्ति, तस्य स्थाने मूर्धन्यषकारादेशप्राप्तिः। केन? ष्टुनाष्टु इति सूत्रेण तस्य प्रवृत्तिः अस्ति, परं तदभीष्टं नास्ति। यतः पाणिनिना सूत्रं निर्मितं। न पदान्तात् टोरणाम्। पदान्तात् टवर्गात् परस्य अनामः स्तोः स्टुर् न स्यात्। पदान्त टवर्ग से परे अनाम नाम भिन्न यदि किमपि भवति तत्र सकार टवर्गयोः स्थाने षकार टवर्गौ न स्तः इति निषेध शास्त्रं, निषेध सूत्रम्। सट् सन्तः। अत्र टवर्गात् परं दन्तसकारः सन्तः इत्यत्र विद्यते। अत्र ष्टुनाष्टुः इति सूत्रेण सकारस्थाने दन्तसकारस्थाने मूर्ध्न्यादेशः भवेत्, परं सूत्रमागतं न पदान्तात् टोरणाम्। पदान्तात् पदान्त टवर्ग पदान्तं भवेत् और पदान्ते टवर्गः टकारः टवर्गः भवेत्। ततः परं यदि सकारः तस्य दन्तसकारस्थाने मूर्ध्न्यादेशः न भवति इति आशयः। अतः सट् सन्तः अत्र ष्टुनाष्टु इति सूत्रेण मूर्ध्न्यादेशे प्राप्ते तस्य न पदान्तात् टोरणाम् इति सूत्रेण निषेधे कृते सट् सन्तः इत्येव। अनेनैव प्रकारेण सट् ते अत्रापि टवर्गस्य प्राप्ति टवर्गस्य स्थाने, परं न पदान्तात् टोरणाम्। अत्र सट् ते इति अस्ति, तत्र ष्टुनाष्टु इति सूत्रेण ष्टुत्वे प्राप्ते सति न पदान्तात् टोरणाम् इति सूत्रेण तस्य निषेधे कृते सट् ते एतावदेव रूपम्। पदान्तात् किम्? अत्र पदान्तात् किम् इति किमर्थम्? अत्र प्रश्नः समापतितः। पदान्तात् इति कथं पठितं, किमर्थं पठितं? सामान्यमेव सामान्यतया अस्य अर्थः एवमेव भवेत्। टवर्गात् परस्य अनामः स्तोः स्टुर् न स्यात्। पदान्तात् इति किमर्थं? तर्हि पदान्ते पठिते सति को लाभः? तत्र पश्यन्तु, तत्र एकः प्रयोगः आगच्छति, ईट्टे ईट्टे। अत्र ईट्टे, अत्र ईट् इति टवर्गः ते इति अस्ति, परम् ईट् इत्यत्र पदान्तात् टवर्गात् परं भवेत्, तर्हि टवर्गादेशः न भविष्यति। और ईट् ते, अत्र ईट् इति पदान्तं नास्ति, अत्र पदान्तत्वं नास्ति, यथा तस्य निषेधः न संजातः। तत्र ष्टुनाष्टु इति सूत्रेण टवर्गे कृते ईट्टे इति अभीष्टं रूपम् अस्ति। अतः यदि अत्र पदान्त निर्देशः न स्यात् चेत् ईट् ते इत्यत्रापि ष्टुत्वस्य निषेधः स्यात्, तदभीष्टं नासीत्। अतः पदान्त इति पदं तत्र निविष्टम्। टोः किं? टवर्गात् परमेव इति किं? तो सर्पिस्तमम्। तस्य उदाहरणमस्ति सर्पिष्तमम्। तो सर्पिष्तमम् इति टवर्गात् परमेव न भवति। नो अगर यदि तत्र टवर्गात् परं टवर्गात् इति प्रयोगः इति पदस्य निवेशः न स्यात् चेत् सर्पिष्तमम् इति अस्ति। अत्रापि ष्टुनाष्टु इति सूत्रेण ष्टुत्वं भवति, परं
यदि तत्र टवर्गात् परमिति न क्रियते चेत् मूर्धन्यषकारात् परमपि भवितुमर्हति। तस्य निवेशः, तस्य प्रवृत्तिः, निषेधः भवितुमर्हति। परं यदि टवर्गात् इति पठितं तर्हि टवर्गात् परं यः दन्त्यसकारः अथवा तवर्गः तत्र इष्टुत्वं भविष्यति, तत्र निषेधः अनेन सूत्रेण न भविष्यति। तो तत्र इष्टुत्वम् अभीष्टमस्ति। अगर टवर्गात्, यदि टवर्ग इति निवेशः इति पदस्य तत्र प्रयोगः न क्रियते चेत् सर्पिस्तमम् अत्र यदभीष्टमस्ति तस्य तत् रूपं न सिद्ध्येत। यतोहि यत्रापि निषेधः स्यात् तो सर्पिस्तमम् इत्येव स्यात्, सर्पिष्टमम् इति रूपस्य सिद्धिः न भवेत्। अतः तत्र पदान्तात् टवर्गात् इति पठितम्। टवर्गात् एव एष सूत्रं निषेधार्थं प्रवर्तते, अन्यत्र न। अतः सर्पिस्तमम् अत्र टवर्गात् परं तवर्गः नास्ति। अतः तस्य तवर्गस्य इष्टुत्वे कृते सति सर्पिष्टमम् इति सूत्रम् इति पदम् इति रूपं सिद्ध्यति। अनेनैव प्रकारेण अनाम्नवति नगरीणाम् इति वाच्यम्। अनाम्नवति, अनाम् नाम भिन्न, अनाम्नवति नगरीणाम् इति वाच्यम्। एतद् वार्तिकम् आगच्छति। तो नाम, नवति और नगरी को छोड़कर अन्यत्र इष्टुत्व का निषेध कहना चाहिए। अत्रापि इष्टुत्वम् आगच्छति। षण् नवतिः, षट् नवतिः अस्ति। तो षड् नवतिः नाम भिन्न अनाम नवति नगरीणाम इति वाच्यम्। अर्थात नवति, नवति और नगरी इत्यत्र तो इष्टुत्वम् नगरी को छोड़कर अन्यत्र नाम भिन्न नवति नगरीणाम इति वाच्यम्। अस्य अयम अभिप्रायः यद नाम नवति और नगरी को छोड़कर अन्यत्र इष्टुत्व का निषेध कहना चाहिए। अर्थात नाम षड् नवति अत्र तो ष्टुनाष्टु इति सूत्रेण इष्टुत्वं भवति। अतः षड् नवति इत्यत्र टवर्गस्य योगे षण् तत्र अस्ति। अतः नवति इत्यत्र इत्यस्यापि स्थले किं जातं, ष्टुत्वेन तत्र नकारस्य णकारे कृते षण्णवति षड् नगरीयः। अनेनैव प्रकारेण वस्तुतः अत्र किमस्ति, अत्र एवं चिन्तनीयं, षड् नाम अत्र किमस्ति, षट् नाम इस दशा में पदांत टवर्ग डकार से पर तवर्ग नकार को न पदांता टोह अनाम इति सूत्रेण तत्र निषेधः प्राप्यते। यद्यपि ष्टुनाष्टु इति सूत्रेण तत्र इष्टुत्वं प्राप्यते, परं षड् नाम अत्र टवर्गात् न पदान्तात् टोर् नाम, टवर्गात् परम् अस्ति तवर्गः, अतः तत्र इष्टुत्वस्य निषेधः प्राप्यते। परं सूत्रम् आगतम् अनाम नवति नगरीणाम् इति वाच्यम्। तो प्रकृतवार्तिकेन तत्र निषेधः सञ्जातः। निषेधे कृते सति ष्टुनाष्टु इति सूत्रेण इष्टुत्वेन णकारे कृते षड् णाम् इति जातम्। षड् णाम अत्र डकारः अस्ति इदानीं पर्यन्तं। तो षड् नाम इति कृते सति प्रत्यये भाषायां नित्यम् एकं वार्तिकम् अस्ति। प्रत्यये भाषायां नित्यम्, अर्थात इस अनेन वार्तिकेन नाम के अनुनासिक णकार के परे होने से पूर्व डकारस्य स्थाने, यतः पूर्व षड् इत्यस्य डकारः अस्ति, तस्य स्थाने आन्तरतम्येन अनुनासिके कृते सति षड् डकारस्य स्थाने णकारे कृते सति प्रत्यय भाषायां नित्यम् इति वार्तिकस्य वार्तिकेन तत्र आन्तरतम्येन डकारस्य स्थाने अनुनासिके कृते तर्हि णकारः सञ्जातः। अनुनासिकः कः,
टठ ढण णकारे कृते सति षण्णाम् इति जातम्। अनेनैव प्रकारेण षड्नवतिः अत्र ष्टुनाष्टु सूत्रेण ष्टुत्वे प्राप्ते परं न पदान्ताट्टोरणाम् इति सूत्रेण टवर्गात् परे तवर्गः अस्ति, अतः तत्र ष्टुत्वस्य निषेधे प्राप्ते परं सूत्रं वार्तिकम् आगतम् अनाम्नवति नगरीणाम् इति वाक्यम्। अतः तत्र किं भवति, षड् नकारस्थाने णकारे कृते षड्नवतिः। अत्र किं भवति, यरोनुनासिके नुनासिको वा विकल्पेन अनुनासिकः संजातः। विकल्पेन अनुनासिके कृते षड्नवतिः और षण्णवतिः। यदा न भवति तदा षड्नवति, यदि भवति षण्णवतिः इति रूपं सिद्ध्यति। अनेनैव प्रकारेण षड्नगरीयः तो षड्नगरीयः अत्रापि ष्टुनाष्टु इति सूत्रेण ष्टुत्वे प्राप्ते तत्र न पदान्ताट्टोरणाम् इति सूत्रेण निषेधे कृते तत्र सूत्रम् आगच्छति अनाम्नवति नगरीणां वाच्यम्। अनेनैव प्रकारेण षण्नगरीयः एवमपि षण्नगरीयः तो षण्णवतिः। अनेन प्रकारेण एतेषां रूपसिद्धिः संजायते। अग्रिमं सूत्रमस्ति तोः षि। अस्य सूत्रस्य अर्थः तोः षि, तवर्ग को शकार परे रहते अनेनापि निषेधः एव क्रियते। तोः षि तवर्गात् परं यदि शकारः भवति, यथा अस्ति न पदान्ताट्टोरणाम्, तो नाम भिन्न। पदान्ताट्टवर्गात् परे यदि तवर्गः भवति अथवा दन्त्यशकारः भवति, तत्र ष्टुत्वं न स्यात्। तथैव अनेन सूत्रेण अर्थः क्रियते यत् तवर्गात् परं यदि शकारः भवति दन्त्यशकारः, तस्य स्थाने ष्टुत्वं न भवति। तत्सन्तु सन् षष्ठः। तोः षि तवर्गस्य स्थाने टवर्गः न भविष्यति। तोः षि तो तवर्ग को शकार परे रहते ष्टुत्व नहीं होता है। तवर्गस्य स्थाने टवर्गः न भवति। कदा न भवति, यदा ततः परं मूर्धन्य शकारः भवति। तो मूर्धन्य स्थानीय शकारे परे तवर्गस्य स्थाने टवर्गः न भवति। एतत् निषेधशास्त्रम्। तोः षि तो तवर्गस्य ष्टुत्वं न भवति, न ष्टुत्वं। सन् षष्ठः। षष्ठात्र मूर्धन्य शकारस्य योगे तवर्गः अस्ति नकारः। तवर्गसम्बद्धो तवर्गस्य पञ्चमः वर्णः नकारः अस्ति। तत्र किं भवति, तत्र ष्टुनाष्टुः इति सूत्रेण ष्टुत्वे प्राप्ते परं शास्त्रमागतं तोः षि। तवर्गस्य स्थाने टवर्गः न भवति। कदा न भवति, यदा मूर्धन्य शकार योगः, अर्थात परे ततः परं तवर्गात् परं मूर्धन्य शकारः भवति चेत्, अतः संषष्ठात्र ष्टुत्वं न जातं, तस्य निषेधः। ष्टुनाष्टु इति सूत्रेण ष्टुत्वे प्राप्ते तस्य तोषि इति सूत्रेण निषेधे सन् षष्ठः इति एव रूपम्। अनन्तरं झलां जशो अन्ते झलाम् अत्र किमस्ति, पदान्ते झलां जसस्यु। पदान्ते ये वर्णाः, पदान्ते ये झल वर्णाः, तेषां स्थाने जस् भवति। तो पदान्ते ये झल वर्णाः तेषां स्थाने झल के भवन्ति। झभै घट धस जब घट दस खप चटत चटत कपय सस सर हल इति इमे वर्णाः, अर्थात् चतुर्थवर्णाः। प्रतिवर्गस्य चतुर्थवर्णाः। प्रत्येक वर्ग प्रतिवर्गं ये
चतुर्थवर्णाः, तृतीयवर्णाः, द्वितीयवर्णाः, प्रथमवर्णाः, और तेषां स्थाने किं भवति? जस् अर्थात् तृतीयवर्णाः इति अनेन विधानं कृतं। पदान्ते परं कदा? पदान्ते। पदान्ते ये झल वर्णाः झ भ घ ढ ध ज ब ग ड द ख प छ ठ थ च ट त क प स स स ह इमे वर्णाः भवन्ति, तर्हि तेषां स्थाने किं भवति? जबगडदस् इति वागीशः इति अस्ति अस्माकं प्रयोगः तत्र। तो वागीशः अत्र किं भवति? वाक् जमा ईशः। वाक् ईशः अत्र अस्माभिः किं करणीयं? तो इति दशायां पदान्तम् अस्ति झल् किं ककारः। पदान्ते किम् अस्ति? झल् ककारः। तो वाक् ईशः अत्र झल् ककारस्थाने किं भवेत्? तत्र ककारस्य स्थाने किं भवेत्? अतः तस्य सादृश्यं द्रष्टव्यम्। तो जस् तत्र किं भवति? कंठस्थानीयः वर्णः ककारः, तस्य स्थाने कंठस्थानीयवर्णः, तस्यैव वर्णः अपि कवर्गादेव स्वीकृतः। जस् मध्ये अस्ति जब गड दस् गकारः, तर्हि ककारस्य स्थाने गकारे कृते सति वर्णसम्मेलने वागीशः इति रूपसिद्धिः, वागीशः इति पदस्य सिद्धिः। तो झलां जसो अन्ते, झलां जसोऽन्ते, झलां स्थाने जसः स्युः, अन्ते पदान्ते इति तात्पर्यम्। यरोनुनासिके नुनासिको वा, यरोनुनासिके नुनासिको वा यरः। तो अत्र किमस्ति? यरोनुनासिके नुनासिको वा, पदांत यर के स्थान में अनुनासिक होने पर अनुनासिक विकल्प से हो। यरोनुनासिके नुनासिको वा, पदांत यर स्थाने, यर के यर प्रत्याहारः यवर हय वरट लण यम गण नम झभय घट दस जब गड दस खप छठत चटतौ कपय सस सर इमे सर्वे वर्णाः। अर्थात यर मध्ये य व र ल, ततः परम पंचम वर्णाः, चतुर्थ वर्णाः, तृतीय वर्णाः, द्वितीय वर्णाः, पंचम वर्णाः, एते सर्वे और सा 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 एते सर्वे यर प्रत्याहार मध्ये आगच्छन्ति वर्णाः। अर्थात हकारः तत्र नास्ति, स्वराः न सन्ति, अन्ये सर्वे वर्णाः आगच्छन्ति। तत्र हकारं विहाय हकारः नागच्छति, तत्र ह नास्ति। अतः यरोनुनासिके नुनासिको वा यरस्थाने, यरः पदान्तस्य अनुनासिके, यरः पदान्तस्य अनुनासिके परे अनुनासिको वा स्यात्। यरः षष्ठ्यन्तं यरस्थाने, यरवर्णानां स्थाने। कथं यरवर्णाः? तो पदान्ते ये स्थिताः यरवर्णाः। ततः परं यदि अनुनासिकम् अस्ति चेत् तेषां यरवर्णानां स्थाने अनुनासिकं भवति विकल्पेन। यथा एतद् मुरारी, किमस्ति? एतद् दकारान्तम् अस्ति, तो एतत् मुरारिः। तो अत्र किम् आगतम्? एतत् मुरारिः, तकारम्, एतत् तकारं, तकारान्तम् अस्ति एतत् इति पदम्, पदान्तम् अस्ति एतत्, पदान्तम् अस्ति तकारः यर् प्रत्याहारेऽपि आगतः। ततः परं मात्रम् अस्ति, किमस्ति? अर्थात् मुरारी अस्ति, एतत् मुरारिः। तो एतत् मुरारिः इति अस्ति, अयं मुरारिः, एतत् मुरारिः है। तो एतत् मुरारिः इति अस्ति। तो अत्र तकारात् परम् अनुनासिकवर्णः अस्ति मकारः, मकारः अनुनासिकवर्णः अस्ति।
यद्यपि ओष्ठवर्णः अपि अस्ति, ओष्ठस्थानीयः अस्ति और अनुनासिकस्थानीयः अस्ति, नासिकास्थानीयः, अतः अनुनासिकवर्णः अस्ति मकारः। अतः तकारस्य स्थाने यरोनुनासिकोनुनासिको वा, यरोनुनासिकेनुनासिको वा, यरोनुनासिकेनुनासिको वा इति सूत्रेण अनुनासिकं जातम्। अनुनासिकत्वेन किं भवति तत्र? अनुनासिकत्वेन तवर्गस्य अन्तिम वर्णः नकारः, अर्थात तवर्गस्य स्थाने तकारस्य स्थाने अनुनासिके परे विकल्पेन नकारे कृते एतन्मुरारिः इति सिद्ध्यति। यदि तत्र न भवति चेत् झलां जसु अन्ते इति सूत्रेण तकारस्य स्थाने दकारे कृते एतद् मुरारी इति सिद्ध्यति। इदानीम् आगतं वार्तिकं प्रत्यये भाषायां नित्यं। प्रत्यये भाषायां नित्यं तन्मात्रम्। तो प्रत्यये भाषायां नित्यम् अत्र अन्यान्यपि उदाहरणानि भवितुमर्हन्ति। तो अन्येषाम् उदाहरणानामपि अस्माकं मनसि तत्र स्थानं भवति चेत् शोभनं। यथा पूर्वं जलां जसो अन्ते, अत्र वागीशः इति एकस्यैव उदाहरणस्य प्रयोगः अस्माभिः कृतः। अन्यान्यपि उदाहरणानि सन्ति। पश्यन्तु, मनाग् हसति, मनाग् हसति, ककारस्य स्थाने गकारः भविष्यति जलां जसो अन्ते इति सूत्रेण। अनेनैव प्रकारेण दिगीशः, जगदीशः, रत्नमुद्धावति, चिदानन्दः, अनेनैव प्रकारेण मधुलिट् गुञ्जति, ककुबीशः, षडाम्राणि, कतिचित् दिनानि, अनेनैव प्रकारेण अत्रापि यरोनुनासिकेनुनासिको वा, अत्रापि उदाहरणानां तथा अन्येषाम् उदाहरणानां तत्र प्रकल्पः अपि अस्ति। जैसे यथा षण्मासाः विकल्पेन भवति। यदि तत्र एतन्मुरारी अनुनासिकस्य प्रयोगः क्रियते चेत् षण्मासाः, नो चेत् षड्मासाः। धिङ्मूर्खः, त्वङ्मनसि, षण्णगर्यः, मन्नीतिः, मत्नीतिः, ककुम्नायकः। अनेनैव प्रकारेण प्रत्यये भाषायां नित्यम् इति वार्तिकम् आगतम्। अत्र अनुनासिकादि प्रत्यय परे हो तो पदांत यर के स्थान में नित्य अनुनासिक आदेश होता है। इदानीं यरोनुनासिकेनुनासिको वा तु विकल्पेन करोति, परं प्रत्यये भाषायां नित्यम् इति वार्तिकम् आगतम्। अनेन निर्णयः कृतः, यदि प्रत्ययः परं भवति चेत् तत्र प्रत्यये अनुनासिकवर्णादि प्रत्ययः कश्चन भवति चेत् तत्र पूर्ववर्णे अनुनासिकः, तत्र पूर्ववर्णस्थाने अनुनासिकवर्णः नित्यं भवेत् इति अनेन सूत्रं प्रकल्पितम्। अतः तन्मात्रम्, तो तत्मात्रम् इति अस्ति। तो तत्मात्रम् इत्यत्र नित्यत्वेन तत्र तवर्गस्य स्थाने तकारस्य स्थाने नकारे कृते सति, यद्यपि यरोनुनासिकेनुनासिको वा इति सूत्रेण विकल्पेन प्राप्तिः, परं प्रत्यये भाषायां नित्यमिति सूत्रेण नित्यत्वेन तस्य प्रयोगः कृतः। अतः तन्मात्रम् इति रूपम्। चिन्मयम्, अत्र मात्रच् इति प्रत्ययः, मयट् इति प्रत्ययः, तन्मात्रम् इत्यत्र मात्रच् प्रत्ययः, चिन्मयम् इत्यत्र मयट् प्रत्ययः। अतः प्रत्ययान्ते प्रत्यये भाषायां नित्यं, प्रत्यये परे नित्यं तत्र अनुनासिकत्वं संजायते। अतः तन्मात्रं चिन्मयं वाङ्मयं षण्णां वाङ्मात्रं अम्मयम् अपमयम् अम्मयम्
मृड्मयं मृण्मयम् अत्र नित्यं भवति। अनेन प्रकारेण अत्र एतत् सर्वं नित्यत्वेन अनेन वार्तिकेन विहितं। यदि प्रत्यये परि एतत् अनुनासिकं करणीयं चेत् तत्र नित्यं भवति, तत्र विकल्पेन न भवति। अग्रिमं सूत्रमस्ति तोर्लि। तोर्लि तवर्गस्य लकारे परे परसवर्णः। तवर्गस्य लकारे परे परसवर्णः तल्लयः विद्वान् लिखति नस्यानुनासिको लः। अत्र एवम् अस्ति, तवर्गस्य लकारे परे परसवर्णः, तो तवर्गस्य लकारे परे परसवर्णः यत्र भवति, यथा अत्रापि परसवर्णः अस्ति हल् सन्धौ, तो तत्र अच् सन्धौ किमासीत्? तत्र पूर्वरूप पररूप इति एवं विधा आसीत्। अत्र परसवर्णः अस्ति, तो सम्बन्धः एव भवति। परसवर्णः परसदृशः तोर्लि तवर्गस्य लकारे परे परसवर्णः। अत्र तवर्गस्य स्थाने, तवर्ग के स्थान में लकार परे होने पर परसवर्ण आदेश होता है। तो लकार परे होने पर परसवर्ण होगा। परम यदि लकारः अस्ति चेत् यथा विद्युत् तत् लयः किमस्ति? तद् लयः। तो तद् लयः सामान्येन अस्ति तत्, तत्र जलां जस्वन्ते इति सूत्रेण किं भविष्यति? जस्त्वं भवति। तद् लयः अस्ति। एवं किं भवति? अत्र एवं कृते सति तत् लयः लीनम्। तो तत् लयः अत्र किं भवति? तोर्लि तवर्गस्य लकारे परे परसवर्णः। तो पूर्वं तवर्गः अस्ति, तद् इत्यत्र तकारः, ततः परं लकारः अस्ति, लयः इत्यस्य लकारः। तो लकार का सवर्णी लकार आदेश हो गया। तो सवर्णी परसवर्णः, परसवर्णी परमस्ति ल, तो लकारस्य सवर्णी ल, तत् ल एव संजातः। तो तत् दकारस्य स्थाने लकारे कृते तल्लयः इति सिद्धिः। तथैव विद्वान् लिखति। तो विद्वान् लिखति अत्र किं करणीयम्? अत्र चिन्तनीयं विद्वान् नकारः अस्ति और लिखति तो नकारस्य स्थाने लकारः, परं तत्र लकारः कीदृक् भवेत्? यतोहि नकारः अनुस्वारः, तर्हि लकारस्य तु नास्ति। तो लकारस्यपि अस्ति। यवलादिधा तेन अनुनासिकास्ते द्वयोर्द्वयो संज्ञा पूर्वं संज्ञा प्रकरणे स्पष्टम्। अतः विद्वान् लिखति इत्यत्र तवर्ग लकारस्य स्थाने तवर्गीयः यः नकारः तस्य स्थाने लकार सवर्णत्वेन भवति, परन्तु अनुनासिकस्थाने नकारः अनुनासिकः, तस्य स्थाने अनुनासिक लकार आदेश एव भवति। अतः विद्वान् लिखति। अत्र चन्द्राकारः चन्द्रबिन्दुः अस्ति आगच्छति। अतः अनेन प्रकारेण विद्वान् लिखति इति भवति। तत्र लकारः तत्र एवम् अस्ति। नकारस्य स्थाने अनुनासिक नकारस्थाने अनुनासिक लकार आगच्छति, विद्वान् लिखति एवं भवति। परम् अत्र नियमः अपि अस्ति। नस्यानुनासिको लः। नस्य नकारस्य स्थाने नकार के स्थान में अनुनासिक लकार ही होगा। लकार का सवर्ण तवर्ग के स्थान में स्थान साम्य से लकार ही हो सकता है। ऋतुलसानां दन्ताः, ऋकारस्यापि दन्त लकारस्यापि दन्त और तवर्गाणां तवर्गस्यापि दन्त स्थानमस्ति। ऋतुलसानां दन्ताः, अतः स्थान साम्यम् अस्ति एव सर्वे जानन्ति। तो अत्र नस्यानुनासिको लः एवं अनेन प्रकारेण अनुनासिकानुनासिक भेदेन यवल द्विधा तेनानुनासिकास्ते द्वयो संज्ञा इति पूर्वमेव स्पष्टमासीत्। अनेनैव प्रकारेण
तस्य नकारस्य स्थाने अनुनासिको लकारः भविष्यति इति सिद्धम्। अनेनैव प्रकारेण अन्यान्यपि उदाहरणानि सन्ति। चिल्लीनः, चिदलीनः, चिल्लीनः, तदलीनः, तल्लीनः, तो तदलीला, तल्लीला, धीमान् लिखति, धीमान् लिखति, इस अनेनैव प्रकारेण बुद्धिमान् लिखति, कुशान् लातीति, कुशान् लाति, कुशान् लाति, जगत् लीयते, जगल् लीयते, हनुमान् लंकां दहति, हनुमान् लंकां दहति। तो अनेनैव प्रकारेण अन्यान्यपि उदाहरणानि अत्र विद्यन्ते। अग्रिमम् अस्ति तावत् उदस्थास्तम्भोः, उदः स्थास्तम्भोः पूर्वस्य, उदः स्था स्तम्भोः पूर्वस्य, एतत् सूत्रमस्ति। उदः स्था स्तम्भोः पूर्वस्य। सामान्यतया उदः परयोः स्थास्तम्भयोः पूर्वसवर्णः। उदः परयोः स्थास्तम्भोः पूर्वसवर्णः। उद उपसर्ग से पर, उद पूर्वकम्, उद उपसर्गात् परं स्था स्तंभयोः, स्थापदम और स्तंभपदम भवति चेत् किं भवति? उद पूर्वक, उद उपसर्ग से पर स्था और स्तंभ धातुओं के स्थान में पूर्व सवर्ण अर्थात पूर्व वर्ण का सवर्ण आदेश हो, तर्हि स्था स्तंभ परे, स्था स्तंभ ये धातुएं, इन धातुओं के स्थान में पूर्व सवर्ण अर्थात पूर्व वर्ण का सवर्ण आदेश हो। उदः परम, उदः परयोः स्थास्तम्भोः। उदः उत उपसर्ग पूर्वात् परम यदि स्थास्तंभ धातु तः तर्हि तत्र पूर्वसवर्णः भवति। अनेन प्रकारेण तस्मादित्युत्तरस्य, इदमपि शास्त्रमस्ति। तस्मादित्युत्तरस्य उदः परयोः, उदः परयोः उद उपसर्ग से पर स्था और स्तंभ धातुओं के स्थान में, स्तंभ अत्र षष्ठी अस्ति, उदा इति पंचम्यन्तं, स्था स्तंभयोः इति तत्र स्थानषष्ठी अस्ति। अतः पंचमी निर्देशेन क्रियमाणं कार्यं वर्णान्तरेणाव्यवहितस्य परस्य गेयम्। तो अनेन किमस्ति अस्य सूत्रस्य तत्र भावः उद उपसर्ग से पर स्था और स्तंभ धातुओं के स्थान में पूर्व सवर्ण आदेश होता है, अर्थात पूर्व का सवर्णी हो। इसके जो उदाहरण हैं ये हैं जैसे उत स्थानम और उत स्तंभनम। यहाँ ये ध्यान देना चाहिए कि उद उपसर्ग से स्था और स्तंभ धातु परे हैं, तो स्थानम और स्तंभनम ये दोनों स्था और स्तंभ धातुओं के रूप हैं। अतः इनको पूर्व दकार का सवर्ण आदेश होगा। तो पूर्व सकार ये जो है अत्र अस्ति न, पूर्व सकार से स्था अत्र सकार और स्तंभनम अत्रापि सकारः। तो अतः इनके स्तंभ स्था और स्तंभ धातुओं के रूप हैं, अतः इनको पूर्व दकार का सवर्णी होगा, अर्थात उद में जो दकार है ये उद के दकार का सवर्णी होगा। तो कब हो, कहाँ हो? स्तंभ को पूरे को हो, स्तंभ से बाद में हो, पर हो, इस विचिकित्सा में ये सूत्र आ गया। तस्माद् इत्युत्तरस्य, पंचम्यंत पद का उच्चारण कर जिस कार्य का विधान किया जाता है
वह कार्य जो उस पंचम्यंत के द्वारा बोधित वर्ण से वर्णांतर अन्य वर्ण से अव्यवहित व्यवधान रहित परवर्ण के स्थान में हो, अर्थात निमित्त और स्थानी के बीच अन्य वर्ण नहीं आना चाहिए। अव्यवहित पूर्व या अव्यवहित पर को हो। तो पंचमी निर्देशेन तस्मादित्युत्तरस्य उत्तरस्य अव्यवहित पर को हो कार्य, व्यवधान नहीं होना चाहिए। तो यहां उद है और स्तंभनम है, उद है और स्था है और उद स्तंभ है। तो दकार से अव्यवहित पर वर्ण क्या है? सकार है। उसके स्थान में ये होने का विधान कहा गया है, उसके स्थान में ही होगा, इनको पूर्व सवर्ण होगा। तो उद स्थानम, तो उद के दा के परे जो सा है उसको होना चाहिए, ये निर्देश हो गया सामान्यतया। तो उद है, स्था है, उद है और स्तंभ है। अत्र किम भविष्यति? अत्र अस्माकं चिंतनम तथा भवेत्। एतदर्थम अब उत स्थानम, उच्च स्थानम, समीपम स्थानम, उच्चतम श्रेष्ठतम स्थानम, अत्र अस्माकं पंचमी निर्देशेन क्रियमाणं कार्यं वर्णान्तरेणाव्यवहितस्य परस्य गेयम् इति नियमः सञ्जातः। तो पंचमी निर्देशेन उदः परयोः स्थास्तंभोः पूर्वसवर्णः, उद से परे जो स्था और स्तंभ हैं उनको पूर्व सवर्ण होगा। कब? उद से परे यदि स्था और स्तंभ धातु हों तो उनको पूर्व सवर्ण होगा। तो पूर्व सवर्ण होगा तो किसको कैसे करें? तो उसके नियम में आ गया तस्मादित्युत्तरस्य। एतत् शास्त्रम् आगत्य कथयति पंचमी निर्देशेन विधीयमानं क्रियमाणं कार्यं, पंचमी निर्देशेन क्रियमाणं कार्यं वर्णांतरेण व्यवहितस्य परस्य गेयम्। ओ पंचमी को निर्देश करके जो कार्य किया जाए वो वर्णांतरेण अव्यवहितस्य परस्य गेयम्, जिसको निमित्त मान के किया जाए तो उसके अव्यवहित जो परवर्ण है बिना किसी व्यवधान के है, तस्य स्थले एव तस्य स्थाने एव भवेत् आदेहि परस्य। तो वर्णांतरण अव्यवहितं तु सर्वमेव अस्ति, उदतः परम स्था अस्ति, उदतः परम स्तंभनम अस्ति। तर्हि परस्य तो सर्वं सर्व तो स्था इत्यस्य स्थाने भवेत् अथवा संपूर्ण स्था स्थाने भवेत्, सकारस्य स्थाने भवेत्। तर्हि सूत्रम् आगतम् आदेहि परस्य। किम्? आदेहि परस्य, परस्य यद् विहितं तत् तस्य आदेः बोध्यम्। तो परस्य भवेत्, तो स्था इत्यत्र समग्रस्य स्थाने भवेत् अथवा स्तंभ इति समग्रस्य स्थाने भवेत्। तर्हि अत्र सूत्रम् आगतम् आदेहि परस्य। परस्य यद् विहितं, पर को जो कार्य किया गया है वो उस पर के आदि को होगा, अर्थात स्था के सकार को होगा, स्तंभ के सकार को होगा। वो पूर्व सवर्ण जो होगा वो पर के आदि को होगा। इति सस्य थः। तो उद स्था स्तंभ हो तो तर्हि तकारस्य पूर्व सवर्णः भवेत्। तो तकारस्य स्थानं किम्? तकारस्य दन्त्य अस्ति, तो तकारस्य और सकारस्य किम् अस्ति? लृतुलसानां दन्ता, तस्यापि दन्त्य अस्ति। अतः सस्य स्थाने किं भवेत् इति चिन्तनीयम्। सकारस्य स्थाने किं भवेत्? यदि थकारः भवेत् चेत् कथं भवेत् इत्यस्मिन् विषये अग्रे चर्चां करिष्यामः। अस्तु तावत् अस्मिन् अभिनव व्याकरण प्रशिक्षणे भवतां सर्वेषां हार्दम् अभिनन्दनं, स्वागतं। सर्वेभ्यो नमो नमः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः।